श्रीगणेशाय नमः। अथ श्री आदित्यहृदयस्तोत्रम्। आदित्यः प्रथमं नाम, द्वितीयं तु दिवाकरः, तृतीयं भास्करः प्रोक्तं, चतुर्थं च प्रभाकरः, पञ्चमं च सहस्रांशु, षष्ठं चैव त्रिलोचनः, सप्तमं हरिदश्वं च, अष्टमं तु अहर्पतिः, नवमं दिनकरः प्रोक्तं, दशमं द्वादशात्मकः, एकादशं त्रिमूर्तिश्च, द्वादशं सूर्य एव तु, द्वादशादित्यनामानि प्रातः काले पठेन्नरः, दुःस्वप्नो नश्यते तस्य, सर्वदुःखं च नश्यते। दद्रुकुष्ठहरं चैव दारिद्र्यं हरते ध्रुवं, सर्वतीर्थकरं चैव सर्वकामफलप्रदम्। यः पठेत् प्रातरुत्थाय भक्त्या स्तोत्रमिदं नरः, मोक्षमायुस्तथारोग्यं लभते मोक्षमेव च। ॐ आदित्याय नमः। ॐ दिवाकराय नमः। ॐ भास्कराय नमः। ॐ प्रभाकराय नमः। ॐ सहस्रांशवे नमः। ॐ त्रिलोचनाय नमः। ॐ हरिदश्वाय नमः। ॐ विभावशवे नमः। ॐ दिनकराय नमः। ॐ द्वादशात्मकाय नमः। ॐ त्रिमूर्तये नमः। ॐ सूर्याय नमः। सर्वरोगनाशक श्री सूर्यस्तवराज स्तोत्रम्। विनियोगः। ॐ श्री सूर्यस्तवराज स्तोत्रस्य श्री वसिष्ठ ऋषिः, अनुष्टुप् छन्दः, श्री सूर्यो देवता, सर्वपापक्षयपूर्वक सर्वरोगोपशमनार्थे पाठे विनियोगः। ऋष्यादिन्यासः। श्री वसिष्ठ ऋषये नमः शिरसि, अनुष्टुप् छन्दसे नमः मुखे, श्री सूर्यदेवाय नमः हृदये, सर्वपापक्षयपूर्वक सर्वरोगापशमनार्थे पाठे विनियोगाय नमः अञ्जलो। ॐ रथस्थं चिन्तयेद्भानुं द्विभुजं रक्तवाससे, दाडिमी पुष्पशङ्काशं पद्मादिभिः अलङ्कृता। ॐ विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः, लोकप्रकाशकः श्रीमान् लोकचक्षुग्रहेश्वरः, लोकसाक्षी त्रिलोकेशः, कर्ता हर्ता तमिस्रः, तपनः तापनः चैव शुचिः सप्ताश्ववाहनः, गभीस्तिहस्तो ब्रध्नश्च सर्वदेव नमस्कृतः। 21 इत्येष स्तव इष्टः सदा मम। श्रीः आरोग्यकरः चैव धनवृद्धि यशस्करः, स्तवराज इति ख्यातः त्रिषु लोकेषु विश्रुतः। यः एतेन महाबहो द्वैसन्ध्यैस्तिमितोदये, स्तौमि मां प्रणतो भूत्वा सर्वपापैः प्रमुच्यते। कायिकं वाचिकं चैव मानसं यच्च दुष्कृतम्, एकजप्येन तत्सर्वं प्रणश्यति ममाग्रतः। एकजपश्च होमश्च सन्ध्योपासनमेव च, बलिर्मन्त्रोऽर्घमन्त्रश्च धूपमन्त्रस्तथैव च, अन्नप्रदाने स्नाने च प्रणिपाते प्रदक्षिणे, पूजितोऽयं महामन्त्रः सर्वव्याधिहरः शुभः। एवम् उक्त्वा तु भगवानः। भास्करो जगदीश्वरः। आमन्त्र्य कृष्णतनयं तत्रैवान्तर्धीयत। साम्बोऽपि स्तवराजेन स्त्वा सप्ताश्ववाहनः। पूतात्मा निरुजः श्रीमान् तस्मात् रोगात् विमुक्तवान्। श्रीसूर्यनामावले विकर्तन विवस्वान मार्तण्ड भास्कर रवि लोकप्रकाशक श्रीमान् लोकचक्षु गृहेश्वरः लोकसाक्षी त्रिलोकेश कर्ता हर्ता तमिस्रः तपन तापन शुचि सप्ताश्ववाहन गभस्तिहस्त ब्रह्मा सर्वदेव नमस्कृत। आदित्यः प्रथमं नाम, द्वितीयं तु दिवाकरः, तृतीयं भास्करः प्रोक्तं, चतुर्थं च प्रभाकरः, पञ्चमं च सहस्रांशु, षष्ठं चैव त्रिलोचनः, सप्तमं हरिदश्वं च, अष्टमं तु अहर्पतिः, नवमं दिनकरः प्रोक्तं, दशमं द्वादशात्मकः, एकादशं त्रिमूर्तिश्च, द्वादशं सूर्य एव तु। द्वादशादित्यनामानि प्रातः काले पठेन्नरः, दुःस्वप्नो नश्यते तस्य, सर्वदुःखं च नश्यते। दद्रुकुष्ठहरं चैव दारिद्र्यं हरते ध्रुवं, सर्वतीर्थकरं चैव सर्वकामफलप्रदम्। यः पठेत् प्रातरुत्थाय भक्त्या स्तोत्रमिदं नरः, सौख्यमायुस्तथारोग्यं लभते मोक्षमेव च। ॐ आदित्याय नमः। ॐ दिवाकराय नमः। ॐ भास्कराय नमः। ॐ प्रभाकराय नमः। ॐ सहस्रांशवे नमः। ॐ त्रिलोचनाय नमः। ॐ हरिदश्वाय नमः। ॐ विभावशवे नमः। ॐ दिनकराय नमः। ॐ द्वादशात्मकाय नमः। ॐ त्रिमूर्तये नमः। ॐ सूर्याय नमः। सर्वरोगनाशक श्रीसूर्यस्तवराजस्तोत्रम्। विनियोगः। ॐ श्रीसूर्यस्तवराजस्तोत्रस्य श्रीवसिष्ठऋषिः, अनुष्टुप् छन्दः, श्रीसूर्यो देवता, सर्वपापक्षयपूर्वक सर्वरोगोपशमनार्थे पाठे विनियोगः। ऋष्यादिन्यासः। श्रीवसिष्ठऋषये नमः शिरसि, अनुष्टुप् छन्दसे नमः मुखे, श्रीसूर्यदेवाय नमः हृदे, सर्वपापक्षयपूर्वक सर्वरोगापशमनार्थे पाठे विनियोगाय नमः अञ्जलो। ॐ रथस्थं चिन्तयेद्भानुं द्विभुजं रक्तवाससे, दाडिमी पुष्पशङ्काशं पद्मादिभिः अलङ्कृता। ॐ विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः, लोकप्रकाशकः श्रीमान् लोकचक्षुग्रहेश्वरः, लोकसाक्षी त्रिलोकेशः, कर्ता हर्ता तमिस्रः, तपनः तापनः चैव शुचिः सप्ताश्ववाहनः, गभस्तिहस्तो ब्रध्नश्च सर्वदेव नमस्कृतः। 21 इत्येष स्तव इष्टः सदा मम। श्रीः आरोग्यकरः चैव धनवृद्धि यशस्करः, स्तवराज इति ख्यातः त्रिषु लोकेषु विश्रुतः। यः एतेन महाबहो द्वैसन्ध्यैस्तिमितोदये स्तौमि मां प्रणतो भूत्वा सर्वपापैः प्रमुच्यते। कायिकं वाचिकं चैव मानसं यच्च दुष्कृतम् एकजप्येन तत्सर्वं प्रणश्यति ममाग्रतः। एकजपश्च होमश्च सन्ध्योपासनमेव च बलिर्मन्त्रोऽर्घमन्त्रश्च धूपमन्त्रस्तथैव च अन्नप्रदाने स्नाने च प्रणिपाते प्रदक्षिणे पूजितोऽयं महामन्त्रः सर्वव्याधिहरः शुभः। एवम् उक्त्वा तु भगवानः भास्करो जगदीश्वरः आमन्त्र्य कृष्णतनयं तत्रैवान्तर्धीयत। साम्बोऽपि स्तवराजेन स्त्वा सप्ताश्ववाहनः पूतात्मा निरुजः श्रीमान् तस्मात् रोगात् विमुक्तवान्। श्रीसूर्यनामावले विकर्तन विवस्वान मार्तण्ड भास्कर रवि लोकप्रकाशक श्रीमान् लोकचक्षु गृहेश्वरः लोकसाक्षी त्रिलोकेश कर्ता हर्ता तमिस्रः तपन तापन शुचि सप्ताश्ववाहन गभस्तिहस्त ब्रह्मा सर्वदेव नमस्कृत। आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं च प्रभाकरः पञ्चमं च सहस्रांशु षष्ठं चैव त्रिलोचनः सप्तमं हरेदश्वं च अष्टमं तु अहर्पतिः नवमं दिनकरः प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रिमूर्तिश्च द्वादशं सूर्य एव तु द्वादशादित्यनामानि प्रातः काले पठेन्नरः दुःस्वप्नो नश्यते तस्य सर्वदुःखं च नश्यति। दद्रुकुष्ठहरं चैव दारिद्र्यं हरते ध्रुवं सर्वतीर्थकरं चैव सर्वकामफलप्रदम्। यः पठेत् प्रातरुत्थाय भक्त्या स्तोत्रमिदं नरः सौख्यमायुस्तथारोग्यं लभते मोक्षमेव च। ॐ आदित्याय नमः। ॐ दिवाकराय नमः। ॐ भास्कराय नमः। ॐ प्रभाकराय नमः। ॐ सहस्रांशवे नमः। ॐ त्रिलोचनाय नमः। ॐ हरिदश्वाय नमः। ॐ विभावशवे नमः। ॐ दिनकराय नमः। ॐ द्वादशात्मकाय नमः। ॐ त्रिमूर्तये नमः। ॐ सूर्याय नमः। सर्वरोगनाशक श्रीसूर्यस्तवराजस्तोत्रम्। विनियोगः। ॐ श्रीसूर्यस्तवराजस्तोत्रस्य श्रीवसिष्ठऋषिः अनुष्टुप् छन्दः श्रीसूर्यो देवता सर्वपापक्षयपूर्वक सर्वरोगोपशमनार्थे पाठे विनियोगः। ऋष्यादिन्यासः। श्रीवसिष्ठऋषये नमः शिरसि। अनुष्टुप् छन्दसे नमः मुखे। श्रीसूर्यदेवाय नमः हृदे। सर्वपापक्षयपूर्वक सर्वरोगापशमनार्थे पाठे विनियोगाय नमः अञ्जलो। ॐ रथस्थं चिन्तयेद्भानुं द्विभुजं रक्तवाससे दाडिमी पुष्पशङ्काशं। पद्मादिभिः अलङ्कृता। ॐ विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुग्रहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः तपनः तापनः चैव शुचिः सप्ताश्ववाहनः गभस्तिहस्तो ब्रध्नश्च सर्वदेव नमस्कृतः। 21 इत्येष स्तव इष्टः सदा मम। श्रीः आरोग्यकरः चैव धनवृद्धियशस्करः स्तवराज इति ख्यातः त्रिषु लोकेषु विश्रुतः। यः एतेन महाबहो द्वैसन्ध्यैस्तिमितोदये स्तौमि मां प्रणतो भूत्वा सर्वपापैः प्रमुच्यते। कायिकं वाचिकं चैव मानसं यच्च दुष्कृतम् एकजप्येन तत्सर्वं प्रणश्यति ममाग्रतः। एकजपश्च होमश्च सन्ध्योपासनमेव च बलिर्मन्त्रोऽर्घमन्त्रश्च धूपमन्त्रस्तथैव च अन्नप्रदाने स्नाने च प्रणिपाते प्रदक्षिणे पूजितोऽयं महामन्त्रः सर्वव्याधिहरः शुभः। एवम् उक्त्वा तु भगवानः भास्करो जगदीश्वरः आमन्त्र्य कृष्णतनयं तत्रैवान्तर्धीयत। साम्बोऽपि स्तवराजेन स्त्वा सप्ताश्ववाहनः पूतात्मा निरुजः श्रीमान् तस्मात् रोगात् विमुक्तवान्। श्रीसूर्यनामावले विकर्तन विवस्वान मार्तण्ड भास्कर रवि लोकप्रकाशक श्रीमान् लोकचक्षु गृहेश्वरः लोकसाक्षी त्रिलोकेश कर्ता हर्ता तमिस्रः तपन तापन शुचि सप्ताश्ववाहन गभस्तिहस्त ब्रह्मा सर्वदेव नमस्कृत। आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं च प्रभाकरः पञ्चमं च सहस्रांशो षष्ठं चैव त्रिलोचनः सप्तमं हरेदश्वं च अष्टमं तु अहर्पतिः नवमं दिनकरः प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रिमूर्तिश्च द्वादशं सूर्य एव तु द्वादशादित्यनामानि प्रातः काले पठेन्नरः दुःस्वप्नो नश्यते तस्य सर्वदुःखं च नश्यते। दद्रुकुष्ठहरं चैव दारिद्र्यं हरते ध्रुवं सर्वतीर्थकरं चैव सर्वकामफलप्रदम्। यः पठेत् प्रातरुत्थाय भक्त्या स्तोत्रमिदं नरः सौख्यमायुस्तथारोग्यं लभते मोक्षमेव च। ॐ आदित्याय नमः। ॐ दिवाकराय नमः। ॐ भास्कराय नमः। ॐ प्रभाकराय नमः। ॐ सहस्रांशवे नमः। ॐ त्रिलोचनाय नमः। ॐ हरिदश्वाय नमः। ॐ विभावशवे नमः। ॐ दिनकराय नमः। ॐ द्वादशात्मकाय नमः। ॐ त्रिमूर्तये नमः। ॐ सूर्याय नमः। सर्वरोगनाशक श्रीसूर्यस्तवराजस्तोत्रम्। विनियोगः। ॐ श्री सूर्यस्तवराजस्तोत्रस्य श्रीवसिष्ठऋषिः, अनुष्टुप् छन्दः, श्रीसूर्यो देवता, सर्वपापक्षयपूर्वक सर्वरोगोपशमनार्थे पाठे विनियोगः। ऋष्यादिन्यासः। श्रीवसिष्ठऋषये नमः शिरसि, अनुष्टुप् छन्दसे नमः मुखे, श्रीसूर्यदेवाय नमः हृदि, सर्वपापक्षयपूर्वक सर्वरोगापशमनार्थे पाठे विनियोगाय नमः अञ्जलो। ॐ रथस्थं चिन्तयेद्भानुं द्विभुजं रक्तवाससे दाडिमी पुष्पशङ्काशं पद्मादिभिः अलङ्कृता। ॐ विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुग्रहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः तपनः तापनः चैव शुचिः सप्ताश्ववाहनः गभस्तिहस्तो ब्रध्नश्च सर्वदेव नमस्कृतः। 21 इत्येष स्तव इष्टः सदा मम। श्रीः आरोग्यकरः चैव धनवृद्धि यशस्करः स्तवराज इति ख्यातः त्रिषु लोकेषु विश्रुतः। यः एतेन महाबहो द्वैसन्ध्यैस्तिमितोदये स्तौमि मां प्रणतो भूत्वा सर्वपापैः प्रमुच्यते। कायिकं वाचिकं चैव मानसं यच्च दुष्कृतम् एकजप्येन तत्सर्वं प्रणश्यति ममाग्रतः। एकजपश्च होमश्च सन्ध्योपासनमेव च बलिर्मन्त्रोऽर्घमन्त्रश्च धूपमन्त्रस्तथैव च अन्नप्रदाने स्नाने च प्रणिपाते प्रदक्षिणे पूजितोऽयं महामन्त्रः सर्वव्याधिहरः शुभः। एवम् उक्त्वा तु भगवानः भास्करो जगदीश्वरः आमन्त्र्य कृष्णतनयं तत्रैवान्तर्धीयत। शाम्बोऽपि स्तवराजेन स्त्वा सप्ताश्ववाहनः पूतात्मा निरुजः श्रीमान् तस्मात् रोगात् विमुक्तवान्। श्रीसूर्यनामावले विकर्तन विवस्वान मार्तण्ड भास्कर रवि लोकप्रकाशक श्रीमान् लोकचक्षु गृहेश्वरः लोकसाक्षी त्रिलोकेश कर्ता हर्ता तमिस्रः तपन तापन शुचि सप्ताश्ववाहन गभस्तिहस्त ब्रह्मा सर्वदेव नमस्कृत। आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं च प्रभाकरः पञ्चमं च सहस्रांशो षष्ठं चैव त्रिलोचनः सप्तमं हरिदश्वं च अष्टमं तु अहर्पतिः नवमं दिनकरः प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रिमूर्तिश्च द्वादशं सूर्य एव तु द्वादशादित्यनामानि प्रातः काले पठेन्नरः दुःस्वप्नो नश्यते तस्य सर्वदुःखं च नश्यते। दद्रुकुष्ठहरं चैव दारिद्र्यं हरते ध्रुवं सर्वतीर्थकरं चैव सर्वकामफलप्रदम्। यः पठेत् प्रातरुत्थाय भक्त्या स्तोत्रमिदं नरः सौख्यमायुस्तथारोग्यं लभते मोक्षमेव च। ॐ आदित्याय नमः। ॐ दिवाकराय नमः। ॐ भास्कराय नमः। ॐ प्रभाकराय नमः। ॐ सहस्रांशवे नमः। ॐ त्रिलोचनाय नमः। ॐ हरिदश्वाय नमः। ॐ विभावशवे नमः। ॐ दिनकराय नमः। ॐ द्वादशात्मकाय नमः। ॐ त्रिमूर्तये नमः। ॐ सूर्याय नमः। सर्वरोगनाशक श्रीसूर्यस्तवराजस्तोत्रम्। विनियोगः। ॐ श्रीसूर्यस्तवराजस्तोत्रस्य श्रीवसिष्ठऋषिः, अनुष्टुप् छन्दः, श्रीसूर्यो देवता, सर्वपापक्षयपूर्वक सर्वरोगोपशमनार्थे पाठे विनियोगः। ऋष्यादिन्यासः। श्रीवसिष्ठऋषये नमः शिरसि, अनुष्टुप् छन्दसे नमः मुखे, श्रीसूर्यदेवाय नमः हृदि, सर्वपापक्षयपूर्वक सर्वरोगापशमनार्थे पाठे विनियोगाय नमः अञ्जलो। ॐ रथस्थं चिन्तयेद्भानुं द्विभुजं रक्तवाससे दाडिमी पुष्पसङ्काशं पद्मादिभिः अलङ्कृता। ॐ विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुग्रहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः तपनः तापनः चैव शुचिः सप्ताश्ववाहनः गभस्तिहस्तो ब्रध्नश्च सर्वदेव नमस्कृतः। 21 इत्येष स्तव इष्टः सदा मम। श्रीः आरोग्यकरः चैव धनवृद्धि यशस्करः स्तवराज इति ख्यातः त्रिषु लोकेषु विश्रुतः। यः एतेन महाबहो द्वैसन्ध्यैस्तिमितोदये स्तौमि मां प्रणतो भूत्वा सर्वपापैः प्रमुच्यते। कायिकं वाचिकं चैव मानसं यच्च दुष्कृतम् एकजप्येन तत्सर्वं प्रणश्यति ममाग्रतः। एकजपश्च होमश्च सन्ध्योपासनमेव च बलिर्मन्त्रोऽर्घमन्त्रश्च धूपमन्त्रस्तथैव च अन्नप्रदाने स्नाने च प्रणिपाते प्रदक्षिणे पूजितोऽयं महामन्त्रः सर्वव्याधिहरः शुभः। एवम् उक्त्वा तु भगवानः भास्करो जगदीश्वरः आमन्त्र्य कृष्णतनयं तत्रैवान्तर्धीयत। साम्बोऽपि स्तवराजेन स्त्वा सप्ताश्ववाहनः पूतात्मा निरुजः श्रीमान् तस्मात् रोगात् विमुक्तवान्। श्रीसूर्यनामावले विकर्तन विवस्वान मार्तण्ड भास्कर रवि लोकप्रकाशक श्रीमान् लोकचक्षु गृहेश्वरः लोकसाक्षी त्रिलोकेश कर्ता हर्ता तमिस्रः तपन तापन शुचि सप्ताश्ववाहन गभस्तिहस्त ब्रह्मा सर्वदेव नमस्कृत। आदित्यः प्रथमं नाम, द्वितीयं तु दिवाकरः, तृतीयं भास्करः प्रोक्तं, चतुर्थं च प्रभाकरः, पञ्चमं च सहस्रांशु, षष्ठं चैव त्रिलोचनः, सप्तमं हरिदश्वं च, अष्टमं तु अहर्पतिः, नवमं दिनकरः प्रोक्तं, दशमं द्वादशात्मकः, एकादशं त्रिमूर्तिश्च, द्वादशं सूर्य एव तु। द्वादशादित्यनामानि प्रातः काले पठेन्नरः। दुःस्वप्नो नश्यते तस्य सर्वदुःखं च नश्यते। दद्रुकुष्ठहरं चैव दारिद्र्यं हरते ध्रुवं सर्वतीर्थकरं चैव सर्वकामफलप्रदा। यः पठेत् प्रातरुत्थाय भक्त्या स्तोत्रमिदं नरः मोक्षमायुस्तथारोग्यं लभते मोक्षमेव च। ॐ आदित्याय नमः। ॐ दिवाकराय नमः। ॐ भास्कराय नमः। ॐ प्रभाकराय नमः। ॐ सहस्रांशवे नमः। ॐ त्रिलोचनाय नमः। ॐ हरिदश्वाय नमः। ॐ विभावशवे नमः। ॐ दिनकराय नमः। ॐ द्वादशात्मकाय नमः। ॐ त्रिमूर्तये नमः। ॐ सूर्याय नमः। सर्वरोगनाशक श्रीसूर्यस्तवराजस्तोत्रम्। विनियोगः। ॐ श्रीसूर्यस्तवराजस्तोत्रस्य श्रीवसिष्ठऋषिः, अनुष्टुप् छन्दः, श्रीसूर्यो देवता, सर्वपापक्षयपूर्वक सर्वरोगोपशमनार्थे पाठे विनियोगः। ऋष्यादिन्यासः। श्रीवसिष्ठऋषये नमः शिरसि, अनुष्टुप् छन्दसे नमः मुखे, श्रीसूर्यदेवाय नमः हृदे, सर्वपापक्षयपूर्वक सर्वरोगापशमनार्थे पाठे विनियोगाय नमः अञ्जलो। ॐ रथस्थं चिन्तयेद्भानुं द्विभुजं रक्तवाससे दाडिमी पुष्पशङ्काशं पद्मादिभिः अलङ्कृता। ॐ विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुग्रहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः तपनः तापनः चैव शुचिः सप्ताश्ववाहनः गभस्तिहस्तो ब्रध्नश्च सर्वदेव नमस्कृतः। 21 इत्येष स्तव इष्टः सदा मम। श्रीः आरोग्यकरः चैव धनवृद्धि यशस्करः स्तवराज इति ख्यातः त्रिषु लोकेषु विश्रुतः। यः एतेन महाबहो द्वैसन्ध्यैस्तिमितोदये स्तौमि मां प्रणतो भूत्वा सर्वपापैः प्रमुच्यते। कायिकं वाचिकं चैव मानसं यच्च दुष्कृतम् एकजप्येन तत्सर्वं प्रणश्यति ममाग्रतः। एकजपश्च होमश्च सन्ध्योपासनमेव च बलिर्मन्त्रोऽर्घमन्त्रश्च धूपमन्त्रस्तथैव च अन्नप्रदाने स्नाने च प्रणिपाते प्रदक्षिणे पूजितोऽयं महामन्त्रः सर्वव्याधिहरः शुभः। एवम् उक्त्वा तु भगवानः भास्करो जगदीश्वरः आमन्त्र्य कृष्णतनयं तत्रैवान्तर्धीयत। साम्बोऽपि स्तवराजेन स्त्वा सप्ताश्ववाहनः पूतात्मा निरुजः श्रीमान् तस्मात् रोगात् विमुक्तवान्। श्रीसूर्यनामावले विकर्तन विवस्वान मार्तण्ड भास्कर रवि लोकप्रकाशक श्रीमान् लोकचक्षु गृहेश्वरः लोकसाक्षी त्रिलोकेश कर्ता हर्ता तमिस्रः तपन तापन शुचि सप्ताश्ववाहन गभस्तिहस्त ब्रह्मा सर्वदेव नमस्कृत। आदित्यः प्रथमं नाम। द्वितीयं तु दिवाकरः, तृतीयं भास्करः प्रोक्तं, चतुर्थं च प्रभाकरः, पञ्चमं च सहस्रांशु, षष्ठं चैव त्रिलोचनः, सप्तमं हरेदश्वं च, अष्टमं तु अहर्पतिः, नवमं दिनकरः प्रोक्तं, दशमं द्वादशात्मकः, एकादशं त्रिमूर्तिश्च, द्वादशं सूर्य एव तु, द्वादशादित्यनामानि प्रातः काले पठेन्नरः, दुःस्वप्नो नश्यते तस्य, सर्वदुःखं च नश्यते। दद्रुकुष्ठहरं चैव दारिद्र्यं हरते ध्रुवं, सर्वतीर्थकरं चैव सर्वकामफलप्रदम्। यः पठेत् प्रातरुत्थाय भक्त्या स्तोत्रमिदं नरः, मोक्षमायुस्तथारोग्यं लभते मोक्षमेव च। ॐ आदित्याय नमः। ॐ दिवाकराय नमः। ॐ भास्कराय नमः। ॐ प्रभाकराय नमः। ॐ सहस्रांशवे नमः। ॐ त्रिलोचनाय नमः। ॐ हरिदश्वाय नमः। ॐ विभावशवे नमः। ॐ दिनकराय नमः। ॐ द्वादशात्मकाय नमः। ॐ त्रिमूर्तये नमः। ॐ सूर्याय नमः। सर्वरोगनाशक श्रीसूर्यस्तवराजस्तोत्रम्। विनियोगः। ॐ श्रीसूर्यस्तवराजस्तोत्रस्य श्रीवसिष्ठऋषिः, अनुष्टुप् छन्दः, श्रीसूर्यो देवता, सर्वपापक्षयपूर्वक सर्वरोगोपशमनार्थे पाठे विनियोगः। ऋष्यादिन्यासः। श्रीवसिष्ठऋषये नमः शिरसि, अनुष्टुप् छन्दसे नमः मुखे, श्रीसूर्यदेवाय नमः हृदे, सर्वपापक्षयपूर्वक सर्वरोगापशमनार्थे पाठे विनियोगाय नमः अञ्जलो। ॐ रथस्थं चिन्तयेद्भानुं द्विभुजं रक्तवाससे, दाडिमी पुष्पशङ्काशं पद्मादिभिः अलङ्कृता। ॐ विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः, लोकप्रकाशकः श्रीमान् लोकचक्षुग्रहेश्वरः, लोकसाक्षी त्रिलोकेशः, कर्ता हर्ता तमिस्रः, तपनः तापनः चैव शुचिः सप्ताश्ववाहनः, गभिष्टिहस्तो ब्रध्नश्च सर्वदेव नमस्कृतः। 21 इत्येष स्तव इष्टः सदा मम। श्रीः आरोग्यकरः चैव धनवृद्धि यशस्करः, स्तवराज इति ख्यातः त्रिषु लोकेषु विश्रुतः। यः एतेन महाबहो द्वैसन्ध्यैस्तिमितोदये स्तौमि मां प्रणतो भूत्वा सर्वपापैः प्रमुच्यते। कायिकं वाचिकं चैव मानसं यच्च दुष्कृतम्, एकजप्येन तत्सर्वं प्रणश्यति ममाग्रतः। एकजपश्च होमश्च सन्ध्योपासनमेव च, बलिर्मन्त्रोऽर्घमन्त्रश्च धूपमन्त्रस्तथैव च, अन्नप्रदाने स्नाने च प्रणिपाते प्रदक्षिणे पूजितोऽयं महामन्त्रः सर्वव्याधिहरः शुभः। एवम् उक्त्वा तु भगवानः भास्करो जगदीश्वरः आमन्त्र्य कृष्णतनयं तत्रैवान्तर्धीयत। शाम्भोऽपि स्तवराजेन स्त्वा सप्ताश्ववाहनः। पूतात्मा निरुजः श्रीमान् तस्मात् रोगात् विमुक्तवान्। श्रीसूर्यनामावले विकर्तन विवस्वान मार्तण्ड भास्कर रवि लोकप्रकाशक श्रीमान् लोकचक्षु गृहेश्वरः लोकसाक्षी त्रिलोकेश कर्ता हर्ता तमिस्रः तपन तापन शुचि सप्ताश्ववाहन गभस्तिहस्त ब्रह्मा सर्वदेवनमस्कृत।